हरि बोला हरि बोला हरि बोला पश्यन्तात्मानवस्थितं चक्रो प्राकृतात्मानो नैन पश्यन्ति चेतसः यदादित्वं गतं तेजो जगद्भासयतेऽखिलं यच्छं गामसि यच्चाग्रो तत्तेजो विद्धि मामगौ गामाविश्वच भूतानि धारयामहमोजसा उष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधं सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविदेद चाहं द्वावैमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुतस्थोऽक्षर उच्यते उत्तमा